इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः। मरीचिः म्रियते अस्मिन् इति मरीचिः रश्मिः इत्यर्थः। वस्तुगत्या मृङ् इति धातोः इचि प्रत्ययः इचि प्रत्ययो न ईचि प्रत्ययः मरीचिः इति भवति। मरणार्थक धातुः मृङ् धातुः। तर्हि म्रियते तमः अंधकारः अस्मिन् इति मरीचिः रश्मिः इत्यर्थः। यदा रश्मिरागच्छति तदा अंधकारो नश्यति इति कृत्वा रश्मिः मरीचिः इत्युच्यते। अनेन शब्देन लक्षणावृत्त्या तेजः विवक्षितं भवति। भगवान्स्तु तेजस्विनामपि तेजस्वी इति कृत्वा मरीचिः इति भगवतः स्तुतिः क्रियते। तेजस्विनामहम् इति गीतायामपि भगवदुक्तिः अस्ति। तस्मात् अत्यंत तेजोवान् इत्यर्थे इति विवक्षायां तादात्म्यारोपं कृत्वा मरीचिः इति भगवान् विशेष्यते इति स्वीकुर्मः। मरीचये नमः। ततः परं दमनः इति दमयितुं शीलम् अस्य इति दमनः। सर्वान् दमयति इत्युक्ते अन्येषां गर्वं नाशयति। ये तत्र स्वस्वपदेषु स्थिताः गर्वं प्राप्नुवन्ति तेषां तादृशं गर्वं नाशयति इत्येवं सर्वनियन्तुः अस्य भगवतः स्वभावः इति कृत्वा दमनः इति भगवान् स्तूयते। दमु उपशमे इति धातुः। तस्मात् धातोः ल्युट् प्रत्ययः कर्तरि ल्युट् प्रत्ययः दमयति इति दमनः। दमनाय नमः इति। ततः परं हंसः इति हन्ति इति हंसः अनुहिंसागत्योः इति धातुः न केवलं हिंसा इत्यर्थे अपि तु गत्यर्थेऽपि अस्ति। तस्मात् धातोः अच् प्रत्यये ततः सक् इति वर्णागमः भवति। तेन हंसः इति आगच्छति। तमो हन्ति अत्र नाशयति इत्येव अर्थं स्वीकृत्य योजनीयं। तमो नाशयति इति सूर्यः सूर्यात्मा उच्यते। भगवान् तादात्म्यारोपेण पूयते सूर्य एव इति विवक्षां कृत्वा हंसाय नमः। ततः परं सुपर्णः इति तत्र पृ धातुः। ततः परं पृ धातोः न प्रत्ययः पर्णम् इति भवति। पक्षः इत्यर्थः। शोभने पर्णे यस्य वर्तेते सः सुपर्णः। शोभने पर्णे शोभने सुन्दरे रमणीये पर्णे अस्य वर्तेते भगवतः सः सुपर्णः इति। एवं कथं भगवान् वर्ण्यते इत्युक्ते द्वासुपर्णा तयुजा सखाय इति मुण्डकोपनिषन्मन्त्रे भगवान् पक्षिरूपेण वर्णितो वर्तते। तदेतत् मनसि निधाय एवं विधः भगवान् अत्र स्तूयते इति स्वीकर्तव्यम्। अथवा सुपर्णशब्देन गरुडं स्वीकृत्य गरुडस्तु भगवतः एव विभूतिविशेषः इत्यभिप्रायेण गरुडवाचकशब्देन भगवान् स्तूयते इत्यपि वक्तुं शक्यते। सुपर्णाय नमः इति। भुजगोत्तमः भुजेन ये गच्छन्ति ते भुजगाः भुजेन गच्छन्ति इति भुजगाः। भुजगानां मध्ये उत्तमः भुजगोत्तमः। भुजगः इत्यत्र भुजशब्दः वर्तते। भुजकौटिल्ये इति धातोः कप्रत्ययः भुजः। एवञ्च कुटिलं गच्छति इत्यर्थः। सर्पः अनेन उच्यते। भुजगशब्देन सर्पः उच्यते। भुजगानाम् उत्तमः भुजगोत्तमः इत्युक्ते अनन्तो वा वासुकिर्वा ग्राह्यः। सर्पाणां मध्ये उत्कृष्टत्वेन देवतारूपेण अस्माभिः प्रकीर्त्यमानाः भवन्ति अनन्तादयः। अनन्तः वासुकिः इत्यादयः। तत्र भगवान् कथं स्तूयते इत्युक्ते अनन्तश्चास्मि नागानां सर्पाणाम् अस्मि वासुकिः इत्येवं गीतायाम् उक्तिर्वर्तते इति कृत्वा भगवानपि भुजगोत्तमः इति स्तूयते इति मन्तव्यम्। भुजगोत्तमाय नमः। अनन्तरं हिरण्यनाभः। हिरण्यमिव नाभिरस्य इति हिरण्यनाभः। हिरण्यमिव हिरण्यं सुवर्णं सुवर्णमिव तेजो युक्तः नाभिः यस्य वर्तते सः हिरण्यनाभः। हिरण्यम् इति तु पूर्वमेव उक्तं पदं हिरण्यशब्देन सुवर्णम् उच्यते इति तु प्रसिद्धं वर्तते लोके। अथवा हिरण्यशब्देन हिरण्मयं पद्मं लक्षणया प्रतिपाद्यते। तादृशं पद्मं नाभौ यस्य वर्तते सः हिरण्यनाभः इति
सुवर्णपद्मं नाभौ यस्य वर्तते सः हिरण्यनाभः इत्येवं विवक्षा वर्तते इत्यपि वर्णयितुं शक्यते। हिरण्यनाभाय नमः इति। ततः परं सुतपाः तपधातोः असुन् प्रत्यये तपः शोभनं तपः यस्य सः सुतपाः। सु इत्यस्य शोभनमित्यर्थः। शोभनं तपः यस्य नरनारायणरूपेण भगवान् तपः कृतवान् इत्यस्ति तर्हि तादृशं तपः यस्य भवति स भगवान् सुतपाः इत्युच्यते। सुतपसे नमः। ततः परं पद्मनाभः इदं पूर्वमेव आगतं। पदधातोर्मनिनि मनिन् प्रत्यये पद्मं। मनिन् प्रत्ययो नाम मन् प्रत्ययः। पदधातोः मन् प्रत्यये पद्मं। नः धातोः इञ् प्रत्यये नाभिः। एवं रूपाणि भवन्ति। पद्ममिव नाभिर्यस्य वर्तते सः पद्मनाभः। पद्ममिव यस्य नाभिरस्ति सः पद्मनाभः। पद्ममिव सुन्दरं नाभिः यस्य। पुष्कराक्षः इति यथा समासः तद्वदेव तत्र अच् प्रत्ययः। अथवा हृदयमेव अस्माकं भक्तानां हृदयमेव पद्मरूपेण प्रकल्प्य तस्य हृत्पद्मस्य नाभौ मध्ये यः अन्तर्यामी भावेन विराजते सः पद्मनाभः इति वा व्याख्यानं कर्तव्यं। पद्मनाभाय नमः। ततः अन्तिमं नाम प्रजापतिः। प्रजानां पतिः प्रजापतिः। प्रजापतये नमः इति चतुर्थी। प्रजाशब्दः पूर्वम् उक्तः। पतिशब्दोऽपि पूर्वं निरूपित एव इति पुनर्न निरूप्यते। पतिः समास एव इति सूत्रं वर्तते इति कृत्वा प्रजापत्येन केवलं पतिशब्दश्चेत् पत्ये नमः इति वक्तव्यम्। इदानीं यदा समासः क्रियते तदा प्रजापतये इति प्रयोक्तुं शक्यते इति कृत्वा प्रजापतये नमः इत्येव चतुर्थ्यन्तं पदं प्रयोक्तव्यम्।